श्री सीतारामाभ्यां नमः। पारायण विधि। श्रीमद् रामायण पूजाक्रमः। ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ओम भूर्भुवस्सुवः। ओम ममोपात्त समस्त दुरितक्षय द्वारा श्री परमेश्वर प्रीत्यर्थम श्री सीतालक्ष्मण भरतशत्रुघ्न हनुमत समेत श्री रामचंद्र प्रसाद सिद्ध्यर्थम श्रीरामचंद्र प्रसादेन धर्मार्थ काम मोक्ष चतुर्विध पुरुषार्थ फल सिद्ध्यर्थम इष्टकाम्यार्थ सिद्ध्यर्थम सर्वपापक्षयार्थम श्री वाल्मीकि रामायण पारायणं करिष्ये। तदर्थं श्रीरामचंद्र पूजां करिष्ये। अस्मिन् पुस्तके श्रीरामचंद्रं ध्यायामि, आवाहयामि, आसनं समर्पयामि, पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि, पंचामृतेन शुद्धोदकेन स्नपयामि, वस्त्रं समर्पयामि, यज्ञोवीतं समर्पयामि, आभरणानि समर्पयामि, श्रीगन्धान् धारयामि, अक्षतान् समर्पयामि, पुष्पैः पूजयामि। ओम केशवाय नमः। ओम नारायणाय नमः। ओम माधवाय नमः। ओम गोविंदाय नमः। ओम विष्णवे नमः। ओम मधुसूदनाय नमः। ओम त्रिविक्रमाय नमः। ओम वामनाय नमः। ओम श्रीधराय नमः। ओम हृषिकेशाय नमः। ओम पद्मनाभाय नमः। ओम दामोदराय नमः। ओम श्रीरामाय नमः। ओम श्रीरामभद्राय नमः। ओम श्रीरामचंद्राय नमः। ओम श्री वेधसे नमः। ओम श्री दासरथये नमः। ओम श्री रघुनाथाय नमः। ओम श्रीनाथाय नमः। ओम श्री सीतायाः पतये नमः। श्री रामचंद्राय नमः। धूपमाघ्रापयामि, दीपं दर्शयामि। धूपदीपानन्तरं क्षीरादि नैवेद्यं समर्पयामि। शुद्धचमनीयं समर्पयामि। ताम्बूलं समर्पयामि। कर्पूर आनंद नीराजनं दर्शयामि। छत्रं धारयामि। चामरं वीजयामि। गीतं श्रावयामि। नृत्यं दर्शयामि। वाद्यं घोषयामि। सुवर्णदिव्या मंत्रपुष्पं समर्पयामि। समस्तराजोपचारा देवोपचारान् समर्पयामि। प्रदक्षिण नमस्कारान् समर्पयामि। सर्वं श्री परमेश्वरार्पणमस्तु। श्रीमद् रामायण पारायण उपक्रमः। अंगन्यासकरन्यासादयः। अस्य श्रीमद्वाल्मीकि रामायण महामन्त्रस्य नारदो भगवान् ऋषिः। अनुष्टुप् छन्दः। श्री सीतालक्ष्मण भरत शत्रुघ्न हनुमत समेत श्रीरामचंद्रो देवता। ओम बीजं धर्मात्मा सत्यसंधश्च रामो दाशरथिर्यदि इति शक्त्यः। पौरुषे चाप्रतिद्वन्द्व सरेनं जहि रावणिम् इति कीलकम्। श्री सीतारामचंद्र प्रसाद सिद्ध्यर्थे जपे विनियोगः। धर्मात्मा अंगुष्ठाभ्यां नमः। सत्यसंधश्च तर्जनीभ्यां नमः। रामः मध्यमाभ्यां नमः। दासरथिर्यदि अनामिकाभ्यां नमः। पौरुषे चाप्रतिद्वन्द्व कनिष्ठिकाभ्यां नमः। सरेनं जहि रावणिं करतल करपृष्ठाभ्यां नमः। धर्मात्मा हृदयाय नमः। सत्यसंधश्च शिरसे स्वाहा। रामः शिखाये वषट्। दासरथिर्यदि कवचाय हुं। पौरुषे चाप्रतिद्वन्द्व नेत्रत्रयाय वौषट्। सरेनं जहि रावणिं अस्त्राय फट्। भूर्भुवस्सुवरोम इति दिग्बन्धः। ध्यानम्। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानां एकदन्तम् उपास्महे। वागीसाद्याः सुमनसः सर्वार्धानाम् उपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननम्। शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिस्पन्निधिं क्रियात्। या कुन्देन्दु तुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्मच्युतशङ्करप्रभृतिभ्यः देवैः सदा पूजिता सा मां पातु सरस्वती भगवती श्वेतपद निःशेषजाड्यापः। दोर्भिर्युक्ता चतुर्भ्यः स्फटिकमणिमयीम् अक्षमालां दधाना। हस्तेनैकेन पद्मं सितमपि च सुकं पुस्तकं चापरेण।
भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् वाल्मीकिर्मुनिसिंहस्य कवितावनचारणः शृण्वन् रामकथानादं को न याति परां गतिम् यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचितसङ्कल्मषम् गोष्पदीकृतवारासिं मसकीकृतराक्षसम् रामायणमहामालारत्नं वन्दे नीलात्मजम् अञ्जनानन्दवं वीरं जानकीशोकनाशनम् कपीसम् अक्षहन्तारं वन्दे लङ्काभयङ्करम् आमिषीकृतमार्ताण्डं गोष्पदीकृतसागरम् तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम् उल्लङ्घ्य सिन्धोः सलिलम् सलीलम् यस्सुकवह्निम् जनकात्मजायाः आदाय तेनैव ददाह लङ्काम् नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननम् काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनम् भावयामि पवमानन्दनम् यत्र यत्र रघुनाथकीर्तनम् तत्र तत्र कृतमस्तकाञ्जलिम् बाष्पवारिपरिपूर्णलोचनम् मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि यः कर्णाञ्जलिसम्पुटे अहरहः सम्यक् पिबत्यादरात् वाल्मीकिर्वदनरविन्दगलितं रामायणाख्यं मधु जन्मव्याधिजराविपत्तिमरणे अत्यन्तसोपद्रवम् संसारं स विहाय गच्छति पुमान् विष्णोः पदं शाश्वतम् तदुपगता समास सन्धियोगम् समधुरोपनतार्थवाक्यबद्धम् रघुवरचरितं मुनिप्रणीतं दशसरसश्च वधं निशामयध्वम् वाल्मीकिगिरिसम्भूता रामसागरगामिनी पुनातु भुवनं पुण्या रामायणमहावदी श्लोकसारसमाकीर्णं सर्गकल्लोलसङ्कुलम् काण्डग्राहमहामिनं वन्दे रामायणार्लवम् वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेतसादासीत् साक्षाद्रामायणात्मना वैदेहीसहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासवे मणिमये वीरासने सुस्थितम् अग्रे वाचेति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परम् व्याख्यान्तं भरतादिभ्यः परिवृतं रामं भजे श्यामलम् वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रास्तः शत्रुघ्नो भरतश्च पार्श्वदलयोः वायुवादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारास्तो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलम् माता रामो मत्पिता रामभद्रो भ्राता रामो मत्सखा राघवेशः सर्वस्वं मे रामचन्द्रो दयाळुः नान्यं देवं नैव जाने न जाने साकेते शरदिन्दुकुन्दधवळे सौधे महामण्डपे पर्यस्तागरधूपदीपललिते कर्पूरदीपोज्ज्वले सुग्रीवाङ्गदजाम्बवत्परिवृतं सौमित्रिणा सेवितम् लीलामानुषविग्रहं रघुवरं रामं भजे श्यामलम् नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमान्निलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यो रामायणपारायणसमापनश्लोका स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः अपुत्काः पुत्तिनः सन्तु पौत्तिनः अधनाः सधनाः सन्तु जीवन्तु शरदां शतम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनम् शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा स याति ब्रह्मणः स्थानं ब्रह्मणा पूज्यते सदा रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः मङ्गलं कोसलेन्द्राय महनीयगुणाब्दये चक्रवर्तितनुजाय सार्वभौमाय मङ्गलम् वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलम्
విశ్వామిత్రాంతరంగాయ మిథిలానగరిపతయః భాగ్యానాం పరిపాకాయ భవ్యరూపాయ మంగళం పితృభక్తాయ సతతం భ్రాతృభిः సహ సీతయా నందితాఖిలలోకాయ రామభద్రాయ మంగళం త్యక్తసాకేతవాసాయ చిత్రకూటవిహారిణే సేవ్యాయ సర్వయమినాం ధీరోదారాయ మంగళం సౌమిత్రిణా చ జానక్యా చాపబాణాసిధారిణే సంసేవ్యాయ సదా భక్త్యా స్వామినే మమ మంగళం దండకారణ్యవాసాయ ఖండితామరశత్రవే గృధ్రరాజాయ భక్తాయ ముక్తిదాయాస్తు మంగళం సాదరం శబరీదత్తఫలమూలాభిలాషినే సౌలభ్యపరిపూర్ణాయ సత్వోద్రిక్తాయ మంగళం హనుమత్సమవేతాయ హరీసాభీష్టదాయినే వాలిప్రమథనాయాస్తు మహాధీరాయ మంగళం శ్రీమతే రఘువీరాయ సేతుల్లంఘితసింధవే జితరాక్షసరాజాయ రణధీరాయ మంగళం ఆసాద్య నగరీం దివ్యాం అభిషిక్తాయ సీతయా రాజాధిరాజరాజాయ రామభద్రాయ మంగళం మంగళాశాసనపరేః మదాచార్య పురోగమే సర్వైశ్చ పూర్వైరాచార్యై సత్కృతాయాస్తు మంగళం కాయేన వాచా మనసేంద్రియైర్వా బుద్ధ్యాత్మనా వా ప్రకృతేః స్వభావాత్ కరోమి యద్యత్ సకలం పరస్మై నారాయణాయేతి సమర్పయామి యదక్షరబ్దభ్రష్టం మాత్రాహీనం చ యద్భవేత్ తత్సర్వం క్షమ్యతాం దేవ శ్రీరాఘవ నమోస్తుతే ఆత్మా త్వం క్షితిజా మతిః ప్రాణాః శరీరం గృహం పూజా తే విషయోపభోగరచనా నిద్రా సమాధిస్థితిః సంచారః పదయోః ప్రదక్షిణవిధిః స్తోత్రాణి సర్వాగిరో యద్యత్ కర్మ కరోమి తత్తదఖిలం రామాస్తు తే పూజనం